नमस्कारः, स्वागतमत्र भवतां सर्वेषाम् अस्मिन् संस्कृतवार्ता प्रसारणे। अहमस्मि बलदेवानन्दसागरः। सम्प्रति अद्यतनवार्ताः। महाराष्ट्रे भावि मुख्यमन्त्रिणो नाम अद्य स्पष्टं भविष्यति। अद्य भाजपा विधायक दलस्य मन्त्रणोपवेशनं मुंबय्याम् आयोज्यते, यत्र नूतनो मुख्यमंत्री निश्चेष्यते। महाराष्ट्रे प्रशासन संरचनायै सम्प्रति भाजपा दलस्य कृते न कापि बाधा अवशिष्यते। राष्ट्रवादी कांग्रेस दलेन उद्घोषितं यत् तत् विधानसभायां बहुमत प्रस्ताव विषयके मतदाने नैव समाविष्टं भविष्यति। इतः शिवसेनायाः मनोवृत्तिरपि सम्प्रति नितराम् अनुकूला परिलक्ष्यते। केन्द्र प्रशासनेन वैदेशिकेषु बैंकेषु तथोक्त रूपेण अवैध धनानि संचितवतां भूयोपि अष्टानां जनानां नामानि गतदिने सर्वोच्च न्यायालयस्य समक्षं प्रकाशितानि। एतान् जनान् विरुध्य न्यायिक प्रक्रिया आरब्धास्ति। एषु डाबर इंडिया प्रचारकः प्रदीप बर्मन्, एकः स्वर्ण व्यापारी, गोवास्थः अपरः खनन समवायश्च समाविशन्ति। प्रशासनेन उपस्थापिते शपथपत्रे प्रोक्तं यद् इमानि नामानि फ्रांस प्रशासनात् अन्येभ्यः देशेभ्यश्च लब्धानि सन्ति। विगतेषु दिनेषु अवैधधनसञ्चेतॄणां नाम प्रकाशनमधिकृत्य भाजपा कांग्रेस दलयोर्मध्ये तीक्ष्णो विसंवादः प्रावर्तत। संसदः शीतकालिकं सत्रम् आगामिनि मासे चतुर्विंशे दिनाङ्के आरभ्य डिसेम्बर मासस्य त्रयोविंशं दिनाङ्कं यावत् अनुवर्तिता इति सम्भाव्यते। एतद् विषयको निर्णयश्च गतदिने नवदिल्ल्याम् आयोजिते संसदीय विषयाणां मन्त्रिपरिषत् समितेः मन्त्रणोपवेशने गृहीतः। भाविन्यधिवेशने महत्वाधायि विधेयकानि अधिकृत्य चर्चा भविता इति कृत्वा शासनाधिरूढ संयुतेः कृते सत्रमेतत् सर्वथा समधिकतरं महत्वम् आदधाति। हुदहुद चक्रवात प्रकोपात् सप्ताहद्वयानन्तरं साम्प्रतम् अरब सागरात् उत्थितः नीलोफर चक्रवातः भारत पाकिस्तानयोः तटीय क्षेत्राणि अभिलक्ष्य अग्रेसरं दृश्यते। साम्प्रतं चक्रवातोयं सुदूरवर्तिनी ओमान प्रदेशे विद्यते। पश्चिम बंगालस्य वर्धमान विस्फोट प्रकरणं न केवलं आतंक दृष्ट्या अपि तु राजनैतिक दृष्ट्या अपि यथोत्तरं संवेदनशीलतां प्रति अग्रेसर दृश्यते। राष्ट्रीय सुरक्षा परामर्शदः अजित डोभालः गतदिने घटनास्थलस्य यात्रां व्यदधात्। अत्रांतरे प्रकरणमेतत् आधृत्य तीक्ष्ण विवादे गतदिने भाजपा तृणमूल कांग्रेस दलयोः कार्यकर्तृद्वयं मृत्युमगात्। भारत वियतनाम देशौ दक्षिण चीन समुद्रे तैलान्वेषण समेतैः विविधैः क्षेत्रैः सम्बद्धान् सप्त सन्धीन् अद्य हस्ताक्षरैः प्रमाणयिष्यति। भारत प्रवास निरतः वियतनाम प्रधानमन्त्री नगुएन तान दुंग अद्य प्रधानमन्त्रिणं श्री नरेन्द्र मोदिनं मिलिष्यति। द्विदिवसीयं अखिल भारतीय संस्कृत पत्रकार सम्मेलनं परश्वः प्रभृति नवदिल्ल्याम् आयोजयिष्यते। संस्कृत पत्रकारितायाः स्थितिः विकासोपायाश्चेति विषये आयोज्यमानेऽस्मिन् सम्मेलने संस्कृत पत्रकारितायाः ऐतिहासिक पृष्ठभूमिं स्वरूपम् उपयोगितां च आधृत्य संस्कृतजीविनो वार्ताहराः पत्रपत्रिका सम्पादकाश्च स्वस्व विचारान् उपस्थापयिष्यन्ति। अकादम्याः सचिवः डॉ. धर्मेन्द्र कुमारः सूचयति यत् देशस्य विभिन्न राज्यानां प्रायेण 50 पत्रकाराणां सहभागितात्र सुनिश्चिता अस्ति। अवधान राजधानी इति भारतीय मनीषायाः अवधान परम्परायाः अद्भुतो राष्ट्रीय कार्यक्रमो राष्ट्रीय राजधान्यां देहल्याम् आगामिनि मासे द्वितीय दिनाङ्कात् आरब्धा। अष्टदिवसात्मके अस्मिन् कार्यक्रमे सुख्यातः सहस्रावधानी डॉक्टर नागफणि शर्मा व्यासासनम् आसाद्य महासरस्वत्याः अनुकम्पया स्वीय प्रतिभायाः स्मरणशक्तेः धारणा क्षमतायाश्च प्रावीण्यं प्रदर्श्य समुपस्थितान् सामाजिकान् सहृदयान् विदुषश्च सारस्वतानन्देन अनुरञ्जयिष्यति। हैदराबादस्य सरस्वती अवधान अकादम्या आयोज्यमाने अस्मिन् कार्यक्रमे राष्ट्रस्य अनेके सुख्याताः संस्कृतानुरागिणो विद्वांसश्च समुपस्थास्यन्ते इति सूच्यते। अनेन सहैव सम्पन्नतामाप्नोति संस्कृतवार्ता प्रसारणमिदं। श्वः नूतना वार्ताः आदाय पुनः आगमिष्यामः। भवेत्तावच्छुभं मङ्गलम्।